सप्ततितमः सर्गः। देवान्तकादिवधः। नरान्तकं हतं दृष्ट्वा चोक्रोशुनैरृतष्टभाः देवान्तकस्त्रिमूर्धा च पौलस्त्यश्च महोदरः आरूढो मेघसङ्काशं वानरेन्द्रं महोदरः वालिपुत्रं महावीर्यमभिदुद्राववीर्यवान् भ्रातृव्यसनसंतप्तस्तथा देवान्तको बले आदाय परिघं दीप्तमङ्गलं समभिद्रवत रथामादित्यसङ्काशं परमवाजिभिः आस्थाय त्रिशिरावीरो वालिपुत्रमनाथाभ्यजात स त्रिभिर्देवदर्पघ्नैर्नैरतेन्द्रैरभिद्युतः वृक्षमुत्पाटयामास महाविटपमङ्गदः देवान्तकाय तं वीरश्चिक्षेप सहसाङ्गदः महावृक्षं महाशाखं चक्रो दीप्तमिवाशनिं त्रिशिरास्थं प्रचिच्छेद शरैराशिविशोपमैः सवृक्षं कृतमालोक्य उत्पपात तदाङ्गदः सववर्षततो वृक्षान् शैलांश्च कविकुञ्जरः तान् प्रचिच्छेद संक्रुद्धस्त्रिशिरा निशितैश्चरैः परिघाग्रेण तान् वृक्षान् बभञ्ज च सुरान्तकः त्रिशिराश्चाङ्गदं वीरमाभितुद्रावसायकैः गजेन समभिद्रुत्य वालिपुत्रं महोदरः जखानोरसि संक्रुद्धस्तोमरैर्वज्रसन्निभैः देवान्तकश्च संक्रुद्धः परिघेन तदाङ्गदम् उपगम्याभिहत्याशो व्यापचक्रामवेगवान् स त्रिभिर्नैरृतश्रेष्ठैर्युगपत् समभिद्रुतः न विव्यथे महातेजा वालिपुत्रः प्रतापवान् स वेगवान् महावेगं कृत्वा परमदुर्जयः तलेन भृत्यमुत्पत्य जघानास्य महागजं तस्य तेन प्रहारेण नागराजस्य संयुगे पेततुर्लोचने तस्य विननाशसरावणः विषाणं चास्य निष्कृष्य वालिपुत्रो महाबलः देवान्तकमभिप्लुत्य ताडयामास संयुगे स विह्वलितसर्वाङ्गो वातोद्धूत इव द्रुमः लाक्षारस सवर्णञ्च शुश्राव रुधिरं मुखात् अथाश्वस्य महातेजाः कृच्छ्राद्देवान्तको बली आविध्य परिघं घोरमाजघान तदाङ्गदं परिघाभिहतश्चापि वानरेन्द्रात्मजस्तदा जानोभ्यां पतितो भौमो पुनरेवोत्पपातः तमुत्पतन्तं त्रिशिरास्त्रिभिर्बाणैरजिम्मगैः घोरैर्हरिपतेः पुत्रं ललाटेऽभिजगानः ततोऽङ्गदं परिक्षिप्तं त्रिभिर्नैरृतपुङ्गवैः हनुमानपि विघ्नाय नीलश्चापि प्रतस्तुतः ततश्चिक्षेपशैलाग्रं नीलस्त्रिशिरसे तदा तद्रावणसुतोऽधीमान् बिभेदानुशितैश्चरैः तद्बाणाशितनिर्भिन्नं विदारितशिलातलं सविस्फुल्लिङ्गं सज्ज्वालं निपपात गिरेशिरः ततो जृम्भितमालोक्य हर्षाद्देवान्तकस्तदा परिघेणाभिदुद्राव मारुतात्मा जमाहवे तमापतन्तमुत्प्लुत्य हनुमान् मारुतात्मजः आजघान तदा मूर्ध्नि वज्रकल्पेन मुष्टिना शिरसि प्रहरन्वीरस्तदा वायुसुतो बली नादेनाकम्पयच्छैव राक्षसान् स महाकपिः समुष्टि निष्पिष्ठा विकीर्णमूर्धा निर्वान्तदन्ताक्षिविलम्बजिह्वः देवान्तको राक्षस राजसोनुः गतासुरव्यां सहसा पपात तस्मिन् हते राक्षसयोधमुख्ये महाबले संयति देवशत्रौ क्रुद्धस्त्रिमूर्धा निशिताग्रमुग्रम् अवर्ष नीलोरसी बाणवर्षं महोदरस्तु संक्रुद्धः कुञ्जरं पर्वतोपमं भूयः समधिरुह्याशो मन्दरं रश्मिमानिव ततो बाणमयं वर्षं नीलस्योरस्य पातयत् गिरौ वर्षं तडिच्चक्रचापवानिमतो यदः ततः शरौघैरभिवर्ष्यमाणो विभिन्नगात्रः कपिसैन्यपालः नीलो बभूवाथ निसृष्टगात्रो विष्टम्बितस्तेन महाबलेन ततस्तु नीलः प्रतिलभ्यसंज्ञां शैलं समुत्पाट्य सवृक्षषण्डं ततः समुत्पत्य भृशोग्रवेगो महोदरन्तेन जघानमूर्ध्नि ततस्य शैलेन्द्रनिपातभग्नो महोदरस्तेन महाद्विपेन विपोथितो भूमितले गताचुः पपातवज्राभिहतो यथाद्रिः पितृव्यन्निहितं दृष्ट्वा त्रिशिराश्चापमादते हनुमन्तं च संक्रुद्धो विव्याध निशितैश्चरैः स वायुसूनुः कोपितश्चिक्षेप शिखरं गिरेः त्रिशिरास्तच्छरैस्तीक्ष्णैर्बिभेद बहुधा बली तद्व्यर्थं शिखरं दृष्ट्वा द्रुमवर्षं महाकपिः विससर्जरणे तस्मिन् रावणस्य सुतं प्रति तमापतन्तमाकाशे द्रुमवर्षं प्रतापवान् त्रिशिरा निशितैर्बाणैश्चिच्छेद च ननाद च ततो हनुमनात्प्लुत्य हयां स्त्रिशिरसस्तदा विदधारनकैक्रुद्धो गजेन्द्रं मृगराडिव अथ शक्तिं समादाय कालरात्रिमिवान्तकः चिक्षेपानिलपुत्राय त्रिशिरा रावणात्मजः दिवः क्षिप्तामिवोल्कां तां शक्तिं क्षिप्तामसङ्गतां
गृहीत्वा हरिशार्दूलो बभञ्ज च ननाद च तान् दृष्ट्वा घोरसङ्काशां शक्तिं भक्तां हनूमता प्रहृष्टा वानरगणा विने दुर्जलदा इव ततः खड्गं समुद्यम्य त्रिशिरा राक्षसोत्तमः निजघान तदा व्यूढे वायुपुत्रस्य वक्षसि खड्गप्रहाराभिहतो हनुमान् मारुतात्मज आजघानः त्रिशिरसं तलेनोरसि वीर्यवान् स तलाभिहतस्तेन स्रस्तहस्तायुधो भुवि निपपातमहातेजास्त्रिशिरास्त्यक्तचेतनः स तस्य पततः खड्गं समाच्छिद्य महाकपिः नानादगिरिसङ्काशास्त्रासयन् सर्वनैरतान् अमृष्यमाणस्तं घोषमुत्पपात निशाचरः उत्पत्य च हनुमन्तं ताडयामास मुष्णिना तेन मुष्टिप्रहारेण सञ्चुकोप महाकपिः कुपितश्च निजग्राह किरीटे राक्षसर्षभम् हनुमान् रोषताम्राक्षो राक्षसां परवीरः स तस्य शीर्षाण्यसिनाशितेन किरीटजुष्टानि च कुण्डलानि क्रुद्धः प्रचिच्छेद सुतो निरस्य त्वष्टुः सुतस्येव त्रिशिरांसि चक्रः तान्यायताक्षाण्यगसन्निभानि प्रदीप्तवैश्वानरलोचनानि पेतुः शिरांसीन्द्ररिपोरधरण्यां ज्योतिंषि मुक्तानि यथार्थमार्गात् तस्मिन् हते देवरिपो त्रिशीर्षे हनूमता शक्रपराक्रमेण नेदुः प्लवङ्गाः प्रचचालभूमि रक्षांस्यथो दुद्रुविरे सम्मतात् हतं त्रिशिरसं दृष्ट्वा तथैव च महोदरं हातो प्रेक्ष्य दुराधर्षौ देवान्तकनरान्तकौ चुकोप परमामर्षि मत्तो राक्षसपुङ्गवः चक्राहार्चिष्पतीं घोरां गदां सर्वायसीं शुभां हेमपट्टपरिक्षिप्तां मांसशोणितफेनिलां विराजमानामपुषा शत्रुशोणितरञ्जितां तेजसा सम्प्रदीप्ताग्रां रक्तमाल्यविभूषितामैरावतमहापद्मसार्वभौमभयावहां कथामादाय संक्रुद्धो मत्तो राक्षसपुङ्गवः हरीन् समभिदुद्रावायुगान्ताग्निरिवज्ज्वलन् अतर्षभः समुत्पत्य वानरो रावणानुजं मत्तानीकमुपागम्य तस्थौ तस्याकृतो बलि तं पुरस्तात् स्थितं दृष्ट्वा वानरं पर्वतोपमम् अजघानो रसिक्रुद्धो गदया वज्रकल्पया स तया बिहतस्तेन गदया वानरषभः भिन्नवक्षाः समाधूतः शुश्राव रुधिरं बहु स सम्प्राप्य चिरात् संज्ञां वृषभो वानरषभः क्रुद्धो विस्फुरमाणोष्ठो महापार्श्वमुदेक्षतः स वेगवान् वेगदभ्युपेत्य तं राक्षसं वानरयूथमुख्यः संवर्त्य मुष्टिं सहसा जघानाबाह्वन्तरे शैलनिकाशरूपः सकृत्तमूलः सहसैव वृक्षः पपात भूमौ क्षतजोक्षिताङ्गः तां चास्य घोरां यमदण्डकल्पां गदां प्रगृह्याशु तदा सहर्षः मुहूर्तमासीत् स गतासु कल्पः प्रत्यागतास्मा सहसासुरारिः उपेत्य सन्ध्याभ्रसमानवर्णः तं वारिराजात्मजमा जगान अभिजग्राहवेगेन गदान्तस्य महात्मनः गृहीत्वा तां गदां भीमामाविध्य च पुनः पुनः मत्तानीकं महात्मानं जघानारणमूर्धनि सस्वया गदया भग्नो विकीर्णदशनेक्षणः निपपात ततो मत्तो वज्राहत इवाचलः विशीर्णनयने भूमौ गतसत्त्वे गतायुषि पतिते राक्षसे तस्मिन् विद्रुतं राक्षसं बलं तस्मिन् हते भ्रातृरावणस्य तैर्नैरृतानां बलमर्णवाभं त्यक्तायुधं केवलजीवितार्थं तुद्रावभिन्नार्णवसन्निकाशमित्यार्षे श्रीमद्रामायणे वाल्मीकियादिकाव्ये चतुर्विंशतिसहस्रकायां संहितायां युद्धकाण्डे देवान्तकादिवधो नाम सप्ततितमः सर्गः। जानकीकान्तस्मरणं। जय जय राम राम।